अभिवादे अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। भारतस्य अध्यक्षे अद्य दिल्ल्यां समारभेत अन्ताराष्ट्रिय सौरसङ्घटन सभा। राष्ट्रपतेः भवेत् सम्बोधनम्। सौरोर्जायाः प्रयोगपरेषु प्रयासेषु सहयोगसंवर्धनाय भवेत् चर्चा। लोकास्थायाः महापर्वणि सूर्यषष्ठ्यां सूर्योदये सति व्रतिनः भगवते भास्कराय अर्घ्यं समर्पयन्तः सन्ति। घट्टेषु गुञ्जायमानानि सन्ति सूर्यषष्ठी पर्वगीतानि। समग्रे अपि देशे सोल्लासम् आचर्यमाणम् एतत् महापर्व। मोन्था इत्याख्येन चक्रवातीय झञ्झावातकारणेन आन्ध्रप्रदेश ओडिशादिराज्यानाम् अनेकेषु क्षेत्रेषु वृष्टिः। विभागेन रक्तवर्णीया सञ्चेतना अस्ति प्रकाशिता। केन्द्रप्रशासनेन सह राज्यप्रशासनानि अपि सम्बद्धव्यवस्थाभ्यः कटिबद्धानि। निर्वाचन आयोगेन प्रकाशिता 12 राज्येषु केन्द्रशासितप्रदेशेषु च गहन पुनरीक्षणपरा बृहती योजना। अद्य प्रभृति समारभ्य अग्रिमवर्षस्य फेब्रुवरी मासस्य 7 दिनाङ्कं यावत् समाप्ता भविष्यति प्रक्रिया। भाजपेति दलेन आयोगस्य संकल्पनायाः कृतं स्वागतं, परं कांग्रेस दलेन प्रश्नाः सन्ति उत्थापिताः। पूर्वैशियावर्ति शिखर सम्मेलने विदेशमन्त्री एस जयशंकरः आतङ्कवादं भृशं प्रहृतवान्। असौ उक्तवान्, आतङ्कवादात् आत्मरक्षणपराः अधिकाराः भारतस्य अपि कथमपि न भवेत् एतस्मिन् प्रकरणे सहमतिः। अथ वार्ताः विस्तृतीकृताः। अद्य दिल्ल्याम् अन्ताराष्ट्रिय सौरसङ्घटनसभा समारभेत। एषा हि सभा भारतदेशस्य आध्यक्षे आयोजिता भवेत्। सभायाम् एतस्यां राष्ट्रपतेः सम्बोधनमपि सङ्कल्पितमस्ति। सौरोर्जायाः प्रयोगपरेषु प्रयासेषु सहयोगसंवर्धनाय चर्चा एतस्यां सभायां भवेत् इति अवधातव्यम्। आस्थायाः परम्परायाः च महापर्व अस्ति सूर्यषष्ठी। छठ इति नाम्ना ख्यातस्य एतस्य महापर्वणः अद्य अन्तिमं दिनमस्ति। व्रतिनः अद्य सूर्योदये सति भगवते भास्कराय अर्घ्यं समर्पयन्तः दृश्यन्ते। अर्घ्यकाले तावत् समग्रस्यापि परिवारस्य सर्वविधशान्त्यर्थं कामनाः अव्रतिभिः क्रियन्ते। तावत् घट्टेषु सूर्यषष्ठी पर्वगीतानि गुञ्जायमानानि सन्ति। वस्तुतः समग्रे अपि देशे सोल्लासम् आचर्यमाणमस्ति एतत् महापर्व। ऋतुविज्ञानविभागेन मोन्था इत्याख्यस्य चक्रवातस्य प्रभावं समीक्ष्य दिनद्वयं यावत् आन्ध्रप्रदेशस्य तटवर्तिक्षेत्रेभ्यः अथ ओडिशा छत्तीसगढ़ राज्याभ्याम् अत्यधिकवृष्टेः रक्तवर्णीया जनसञ्चेतना प्रकाशिता अस्ति। अयं चक्रवातः तावत् द्रुतगत्या पश्चिमां दिशं प्रति संवर्धते। तावत् अयं मोन्था इत्याख्यः चक्रवातः अद्य मछलीपट्टनम काकीनाडा इत्यनयोः मध्ये सायम् उत वा रात्रौ तटं सम्प्राप्नुयात्। केन्द्रप्रशासनं राज्यप्रशासनानि च तावत् अवधानेन सह सर्वविधसहायतार्थं तत्पराणि सन्ति। एतादृशं प्रभावम् अवलोक्य मत्स्यजीविभ्यः बुधवासरं यावत् समुद्रं प्रति नैव गन्तुं निर्देशाः प्रदत्ताः सन्ति। निर्वाचन आयोगस्य गहन पुनरीक्षणक्रमस्य नूतनायाः उद्घोषणायाः अनन्तरं राजनीतिकः संघर्षः समारब्धः अस्ति। तावत् भाजपेति दलेन आयोगस्य एतस्य निर्णयस्य स्वागतं कृतमस्ति। तत्रैव कांग्रेस दलेन एतस्मिन् प्रकरणे प्रश्नाः उत्थापिताः सन्ति। मलेशिया देशस्य राजधान्यां कुआलालम्पुरे आयोजिते 20तमे विदेशमन्त्री एस जयशंकरः भारतपक्षतः वक्तव्यं प्रस्तुतवान्।
एतस्मिन् अवसरे विदेशमन्त्री प्रधानमन्त्रिणः नरेन्द्रमोदिनः पक्षतः शुभकामनाः प्रदाय निरूपितवान् यत् अयं सम्बद्धः मञ्चः क्षेत्रीयसहयोगस्य शान्तेः समृद्धेः च प्रतीकभूतः अस्ति। तावत् आतङ्कवादप्रकरणम् अभिलक्ष्य असौ विशदितवान् यत् विश्वेन आतङ्कवादप्रकरणे शून्यसहिष्णुतायाः नीतिः स्वीकरणीया। तावत् अस्मिन् सन्दर्भे कापि अस्पष्टता नैव भवेत् इति। विदेशमन्त्री तत्रैव अकथयत् यत् परिवर्तनं चलायमानं गतिं द्योतयति, तावत् विश्वं परिवर्तमानानुसारं कार्यं कुर्यात्। असौ इतोपि अवदत् यत् विश्वे जायमानानां संघर्षाणां प्रभावः दूरगामी एव भवति। एतेषां संघर्षाणां कारणेन न केवलम् आन्तरिकपीडा भवति, प्रत्युत खाद्यसुरक्षा, ऊर्जाप्रवाह, व्यापारपरकाः विषयाः बाधिताः भवन्ति। अनुक्रमं तावत् स्वीये समापनवक्तव्ये जयशङ्करः कथितवान् यत् भारतं पूर्ववर्ती एशिया शिखर सम्मेलनं शान्तेः, प्रगतेः अथ समृद्धेः मञ्चम् आमानयति। तत्र च धनात्मकपरिणामानाम् आशाम् अपि करोति भारतदेशः। केन्द्रीय गृहमन्त्री अमितशाहः गतदिने मुम्बै महानगरे ऐषमः भारतसमुद्रीयसप्ताहस्य उद्घाटनं कृतवान्। एतेन साकमेव भारतस्य सामुद्रिकक्षमतायाः समेधनाय अथ ब्लू इकोनॉमी इत्यस्य समुद्रगतार्थव्यवस्थाक्षेत्रस्य सततविकासस्य संवर्धनाय समर्पितस्य 5 दिवसीयस्य एतस्य कार्यक्रमस्य आधिकारिकः शुभारम्भः जातः। तावत् एतस्मिन् हि अवसरे केन्द्रीय पत्तनपोत परिवहन जलमार्गमन्त्री सर्बानन्द सोनोवालं समेत्य महाराष्ट्र राज्यस्य मुख्यमंत्री देवेन्द्र फडणवीसः, गुजरात राज्यस्य मुख्यमंत्री भूपेन्द्र पटेलः, गोवा राज्यस्य मुख्यमंत्री डॉक्टर प्रमोद सावन्तः अथ ओडिशा राज्यस्य मुख्यमंत्री मोहन चरण मांझी इत्येषः अपि समुपस्थिताः अभवन्। एतस्य कार्यक्रमस्य उद्देश्यं भारतं वैश्विकसामुद्रिककेन्द्रत्वेन स्थापनम् इति अस्ति, यस्य अंतर्गतं व्यापारविस्तारेण, प्रौद्योगिकी नवाचारे अथ अन्ताराष्ट्रीय नीति सहयोगे ध्यान केन्द्रितं भविष्यति। अत्र क्रमे गृहमन्त्री अभिव्यक्तवान् यत् भारतं ग्लोबल मैरीटाइम सेक्टर इत्येतस्मिन् क्षेत्रे उदीयमानं शक्तित्वेन अस्ति। पिछले दशक में मैरीटाइम समिट्स ने ये सिद्ध कर दिया है कि मैरीटाइम इकोनॉमी में हमने जो गहरे स्ट्रक्चरल रिफॉर्म्स किए हैं, इसके आधार पर भारत अब एक उभरती हुई सशक्त ताकत बनकर विश्व के मैरीटाइम नक्शे पर आज बड़े दमखम के साथ खड़ा है। भारत की मैरीटाइम स्ट्रेंथ और स्ट्रेटेजिक लोकेशन इस बात से पता चलता है कि हमारी कोस्ट लाइन 11,000 किलोमीटर से लंबी है। 13 कोस्टल राज्य और यूटी और जीडीपी में लगभग 60% योगदान हमारे मैरीटाइम बिजनेस का है। केंद्रीय गृह सहकारिता मंत्री अमित शाह महाराष्ट्र राज्यस्य मत्स्य सहकारी समित्यै गहने समुद्रे मत्स्य ग्रहण नौकाद्वयं समर्पितवान्। अस्मिन् अवसरे असौ संसूचितवान् यत् सम्प्रति 14 इतोपि संख्याकाः ट्रॉलर इत्येताः मत्स्यजीविभ्यः प्रदास्यन्ते। आगामिषु 5 वर्षेषु केन्द्रराज्यप्रशासने मिलित्वा प्रशासनं 200 संख्याकाः नौकाः मत्स्यजीविभ्यः प्रदास्यति इति अवधातव्यम्। सहकारिता मत्स्य पालन में भी हमारे मत्स्य पालन करने वाले सभी भाइयों बहनों के जीवन का आधार बने, इस दिशा में हम आगे बढ़ रहे हैं। 2014-15 में भारत का कुल मत्स्य संपदा का उत्पादन 102 लाख टन था, आज बढ़कर 195 लाख टन तक पहुंचा है। डोमेस्टिक उत्पादन 67 लाख टन था और अब 147 लाख टन 147 लाख टन पहुंचा है और मैरीटाइम उत्पादन 35 लाख से बढ़कर 47 लाख टन पहुंचा है। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः सेशल्स इत्यस्य 2 दिवसीय यात्रायाम् अस्ति। यात्रायाः द्वितीये दिवसे उपराष्ट्रपतिः सेशल्स गणराज्यस्य राष्ट्रपतिं डॉक्टर पैट्रिक
हार्मनी इत्येतम् अथ उपराष्ट्रपतिं सेबेस्टियन् पिल्ले इत्येतम् अपि मिलितवान्। अत्रान्तरे उभयोः देशयोः शीर्षनेतॄणां मध्ये द्विपक्षीयसम्बन्धानां सुदृढीकरणे चर्चा जाता। इतः पूर्वम् उपराष्ट्रपतिवर्यः सेशल्स् देशस्य नवस्य राष्ट्रपतेः डॉक्टर पेट्रिक हार्मनी इत्येतस्य शपथग्रहणसमारोहे सम्मिलितः जातः। वैश्विक संस्कृत मंचः राष्ट्रीये अन्ताराष्ट्रीये च स्तरे संस्कृतस्य संस्कृतेः च संवर्धनार्थं निरन्तरं कार्यं कुरुते। अनतिचिरम् एव एतेन मञ्चेन चतुर्थस्य वैश्विक संस्कृत सम्मेलनस्य आयोजनम् इण्डोनेशिया देशे विहितम्। वैश्विक संस्कृत मंचेन बाली स्थितस्य सुग्रीव हिंदू विश्वविद्यालयस्य अथ यायाशन् धर्मस्थापनम् इत्यस्य च संयुक्त तत्त्वावधाने ऐषमः वैश्विक सम्मेलनस्य आयोजनं कृतम्। सम्मेलनस्य विषयः वर्तते समकालिक समाह्वान समाधाने वैदिक धर्मस्य भारतीय ज्ञान प्रणाल्याः च प्रासंगिकता इति। सुग्रीव हिंदू विश्वविद्यालये आयोजितं गते एतस्मिन् अन्ताराष्ट्रीय सम्मेलने सार्ध-300 विद्वांसः भागं गृहीतवन्तः। एतस्मिन् अवसरे भारतदेशात् विभिन्न विश्वविद्यालयानां कुलपतयः अथ शैक्षिकसमूहस्य ज्येष्ठकार्यकर्तारः उपस्थिताः अभवन्। तत्रैव सांस्कृतिककार्यक्रमाः अपि आयोजितं गताः अथ विद्वांसः शोधपत्राणि अपि प्रस्तुतवन्तः। वैश्विक संस्कृतमञ्चः सुग्रीव हिंदू विश्वविद्यालयेन सह शैक्षणिकसहमतिपत्राणि अपि हस्ताक्षरितवान् इत्यस्ति विशेषः अवधानयोग्यः च विषयः। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।